आदिदेव नमस्तुभ्यं प्रसीदमभास्करा दिवाकरा नमस्तुभ्यं प्रभाकरा नमोऽस्तुते सप्तास्वरथमूरूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमूरूढं सर्वलोकपितामहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महासूरं ब्रह्म विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् बृंहितं तेजसा पुञ्जं वायुमकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् विश्वेशं विश्वकर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करेति रवेति ने सप्तजन्म भवेद्रोगी जन्म कर्म दरिद्रता स्त्रीतैलमधुपांसानि हस्तजेतुरवेति ने न व्याधिशोकदारिद्र्यं सूर्यलोकं च गच्छति इति श्रीशिवप्रोक्तं श्रीसूर्याष्टकं सम्पूर्णम्।